प्रथां कुरुमाहितं श्रीपुरुषं जगते अभीगस्वसर्वां जम्भदं सर्वास्तगभन्वसे श्रीस्तते लक्ष्मीश्च पत्न्यौ होरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनिषाण अमुं मनिषाण सर्वं मनिषाण सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वन्नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति सतिं विश्वस्यात्मेश्वराजविव्याधिनेन्नानां पतये नमो नमो हरिकेशासोपवीतिने पुष्टानां पतये नमो भवस्य हेत्ति जगतां पतये नमो नमो रुद्राजातताविने क्षेत्राणां पतये नमो नमः सूताजाहन्त्याज वनानां पतये नमो नमो रोहितागस्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजा नमो पौरमानायताभिघ्नते च नमः क्षिदते च प्रक्षिदते च नमो मर्किदिकेभ्यो देवानागुं हृदयेभ्यो नमो दिक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दजिद्रन्नीरलोहिता येषां पुरुषाणामेषां पशूनां नाभेर्मा रोमो येषां किञ्चनाममते याते रुद्रशिवा तनूः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तदा नो मृडजीवसे इमागुं रुद्राय तपसे कपर्दिने क्षगद्वीराजप्रभरामहे मतिं यथा नः शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मजस्कृति क्षगद्वीराज नमसा विधेमते यच्चञ्चयोश्च मनुरागते पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकर्मानौक्षन्तमुतमानमुक्षितं मानो वधीः पितरं मोतमातरं प्रियामानः तनुवो रुद्ररीरिषः मानस्तोकेतनचाविस्तमे पञ्चावीचमे त्रिवत्सस्तमे त्रिवत्सातमे तुर्यवाच्चमे तुर्यौहीचमे पष्टवाच्चमे पष्टौहीचम उक्षातमे वशाचमरषभश्चमे वेहच्चमे लद्वाञ्चमे धेनुश्चम आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां अपानो यज्ञेन कल्पतां व्यास्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य कद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत तभ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वाभिवद निगदास्ते भ्राता पुरस्ताद्यमुदागहारात् अन्तर्बहिस्तदत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगं समुद्रेन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशगं हृदयं चाप्यधोमुखम् अधो निष्कादितस्ति महाराजाय नमः गौरी विवाह चतुर्षष्ठी अष्टापदी नमः